श्रीकृष्णपरब्रह्मणे नमः श्रीमद्भगवद्गीता षोडशोऽध्यायः दैवासुरसम्पद्विभागयोगः श्रीभगवानुवाच अभयं सत्वसं शुद्धिः ज्ञानयोगव्यवस्थितिः दानं दमश्च यज्ञश्च स्वाध्यायस्तप आर्जवम् अहिंसा सत्यमक्रोधः त्यागशान्तिरपैशुनम् दया भूतेश्वलोलत्वम मार्दवम श्रीरचबलम तेजः क्षमा धृति शौचम अद्रोहातिमानिता भवन्ति सम्पदम दैवीम अभिजातस्य भारता दम्भो दर्पोऽभिमानश्च क्रोधः पारुष्यमेव च अज्ञानं चाभिजातस्य पार्थसम्पदमासुरीं सम्पद्विमोक्षाय निबन्धायासुरेमता मासु च सम्पदं दैवीम् अभिजातोऽसि पाण्डव द्वौ भूतसर्गौ लोकेस्मिन् दैव आसुर एव च दैवो विस्तरशः प्रोक्तः आसुरं पार्थमे शृणु प्रवृत्तिं च निवृत्तिं च जनार्न विदुरासुराः न ना शौचं नापि चाचारो न ना सत्यं तेषु विद्यते असत्यमप्रतिष्ठं ते जगदाहुरनीश्वरम् अपरस्परसम्भूतम् के मान्य कामहै तुकं एताम दृष्टिम वस्कभ्य नस्कात्मानो अल्पबुद्धयः प्रभवन् युग्रकर्माणा काममाश्रित्य दुस्पूरं दम्भमान मदानविदाह मोह आद गृहीत्वा सदग्राहान प्रवर्तन्ते सुचिव्रताह चिंताम परिमेयाम चा प्रलयान्ता मुभाश्रिदाह कामो भोग परमा एतावदिति निश्चिताः आशापाशशतैर्बद्धाः कामक्रोधपरायणाः ईहन्ते कामभोगार्थम् अन्यायेनार्थसञ्चयान् इदमद्यमया लब्धम् प्राप्स्ये मनोरथम् इदमस्तीदमपि मे भविष्यति पुनर्धनम् असौ मया हतः हनिष्ये चापरानपि ईश्वरोऽहमहं भोगी सिद्धोऽहं बलवान् सुखी आढ्योऽजनवानस्मि कोन्योऽस्तिदृशो मया यक्ष्ये दास्यामि मोदिश्य इत्यज्ञानविमोहिताः अनेकचित्तविभ्रान्ता मोहजालसमावृताः प्रसक्ता काम भोगेशु पतंति नरकेशु च आत्मसंभाविता स्तब्धा यजन्ते नाम यज्ञैस्ते दंभेना विधिपूर्वकम् अहंकारं बलं दर्पं कामं क्रोधं च संश्रिताः मामात्मपरदेहेषु प्रद्विषन्तोऽभ्यसूयकाः तानहं द्विशतः क्रूरान् संसारेषु नराधमान् क्षिपाम्यजश्रमशुभासुरीष्वेव योनिषु आसुरीं योनि निमापन्ना मूढा जन्मनि जन्मनि मामप्राप्यैव कौन्तेय ततो यान्त्यधमां गतिम् त्रिविधं नरकस्येदं द्वारं नाशनमात्मनः कामः क्रोधस्तथा लोभः तस्मादेतत्रयं त्यजेत एतैर्विमुक्तः कौन्तेय तमोद्वारैस्त्रिभिर्नरः आचरत्यात्मनः श्रेयः ततो याति परां गतिम् वर्तते कामकारतः न सिद्धिमवाप्नोति न सुखं न परां गतिम् शास्त्रं प्रमाणं ते कार्याकार्यव्यवस्थितौ ज्ञात्वा शास्त्रविधानोक्तं कर्म कर्तुमिहार्हसि ॐ तत्सद् इति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्म विद्यायाम योगशास्त्रे श्री कृष्णार्जुन संवादे दैवासुर संपद विभाग योगो नाम षोडशोध्याय अथ सप्तशोध्याय श्रद्धात्रय विभाग अर्जुन अवदज ये शास्त्र विधि मुश्रुज्य यजन्ते श्रद्धयान् विताह तेसाम निष्ठात् का कृष्ण सत्वमाहो रजस्तमः ओ